सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। प्रिय मित्राणि, नमस्कारः। संस्कृतवारस्य कालः। श्रावणपूर्णिमां निमित्तीकृत्य श्रावणपूर्णिमायाः पूर्वतनदिनत्रयम् एवं तदनन्तरदिनत्रयं च योजयित्वा संस्कृतवारः इति तस्य आघोषः भारते सर्वत्र प्रचलति। केरळसर्वकारेण तस्य किञ्चित् परिवर्तनं कृतं। तन्नाम आगस्ट् 22तः 29 पर्यन्तं संस्कृतवाराघोषः इति। मित्राणि, संस्कृतभाषां ये जानन्ति, संस्कृतभाषाद्वारा ये पाठयन्ति, संस्कृतस्नेहं ये प्रकटयन्ति, सर्वोपरि संस्कृतनिष्ठां ये प्रदर्शयन्ति, ते सर्वेपि संस्कृतवारस्य आघोषं विपुलरूपेण कुर्वन्ति। उत्तमं कार्यं, श्लाघनीयं कार्यम्। अहं संस्कृतशिक्षकः, अहमपि तत्र भागं स्वीकरोमि। एवं सामूहिकमाध्यमद्वारा संस्कृतेन सम्भाषणं साध्यम् इति प्रदर्शनीयमपि। किमर्थं? संस्कृतभाषा कठिनभाषा, संस्कृतभाषा सवर्णभाषा इति संस्कृतस्य विरोधं ये कुर्वन्ति, तेषां विरोधस्य दूरीकरणाय, परिहासस्य दूरीकरणाय नैव संस्कृतभाषा सरलभाषा, संस्कृतभाषा सर्वेषां भाषा, सर्वजनभाषा संस्कृतभाषा इति प्रदर्शनम् अस्मिन् समाजे अनिवार्यम् अस्ति। तेन कारणेन अद्य भवतां सर्वेषां सम्मुखे अहम् उपविशामि। मित्राणि, संस्कृतभाषायाः प्राचीनताविषये स्पष्टरूपेण वयं वक्तुं न शक्नुमः। कारणं तावत् प्राचीनं। वेदकालस्य या प्राचीनता अस्ति, तावदेव प्राचीनं संस्कृतमपि। अतः प्राचीनताविषये अधिकं वयं वक्तुं समर्थाः न। मित्राणि, एकं कार्यं सत्यं। किं? संस्कृतभाषायाः कृते बहवः महापुरुषाः स्वजीवनं समर्पितवन्तः। स्वस्य जीवनं संस्कृतभाषायाः कृते समर्पितवन्तः। तादृशाः महापुरुषाः, महात्मानः बहवः सन्ति। तेषु एकस्य महापुरुषस्य जीवितकथां वदामि। मित्राणि, काशीनगरे एकः संस्कृतपण्डितः वासं करोति स्म। बहुकालपूर्वं। तस्य पण्डितस्य नाम वाचस्पतिमिश्रः। किं नाम? वाचस्पतिमिश्रः। वाचस्पतिमिश्रस्य यौवनकालः। यौवनकाले वयं सर्वेपि अतिसाहसिकं कार्यं किमपि कर्तुं शक्नुमः। तावती शक्तिः शरीरे भवति, तावत् बलं मनसः भवति यौवनकाले। अतः वाचस्पतिमिश्रः अपि एकं साहसिकं कार्यं कर्तुं निश्चिनोति। किं साहसिकं कार्यं?
तस्मिन् काले ईश्वरविषये ये अधिकं ज्ञानं प्राप्तुम् इच्छन्ति तेषां कृते बहवः ग्रन्थाः समाजे सन्ति। बहुषु ग्रन्थेषु ते अध्ययनं कुर्वन्ति, ज्ञानं प्राप्नुवन्ति। तेषु ग्रन्थेषु विशिष्टः एकः ग्रन्थः आसीत् ब्रह्मसूत्रम्। भगवता वेदव्यासेन रचितं ब्रह्मसूत्रम्। तत् ब्रह्मसूत्रं पठित्वा सामान्यजनाः अर्थं न अवगच्छन्ति। अतः वाचस्पतिमिश्रः किं कृतवान्? तस्य ब्रह्मसूत्रस्य व्याख्यानम् अहं लिखामि इति निश्चयं स्वीकृतवान्। यौवनकाले लेखनम् आरब्धवान्। बहूनि दिनानि अतीतानि, बहवः मासाः गताः, बहूनि वर्षाणि गतानि। तन्मध्ये वाचस्पतिमिश्रस्य विवाहः भवति। कयाचित् उत्तमया महिलया सह तस्य विवाहं तस्य ज्येष्ठाः कारयन्ति। विवाहक्रियानन्तरम् अनुक्षणमेव वाचस्पतिमिश्रः स्वस्य व्याख्यानकर्मणि प्रवृत्तः भवति। ब्राह्ममुहूर्ते उत्तिष्ठति। रात्रौ 10 यावत् व्याख्यानलेखनं कुर्वन् भवति। अन्यत् किमपि कार्यं तस्य मनसि न आसीत्। विवाहानन्तरमपि बहूनि वर्षाणि गतानि। एवं बहूनां वर्षाणाम् अनन्तरम् एकस्मिन् दिने वाचस्पतिमिश्रः स्वस्य व्याख्यानलेखनं समापयति। समापयित्वा सः स्वस्य मुखम् उन्नीतवान्। पुस्तकात् स्वस्य मुखम् उन्नीतवान्। यदा सः मुखम् उन्नीतवान् तदा तस्य पुरतः सः एकां महिलां दृष्टवान्। अकस्मात् स्वस्य पुरतः एका महिला तिष्ठति इति दृष्ट्वा वाचस्पतिमिश्रः तां महिलां पृष्टवान्, भवती का भवति? भवत्याः नाम किं? किमर्थं मम कुटीरम् आगतवती? किं कार्यं, किं प्रयोजनं? सा महिला वाचस्पतिमिश्रस्य एतं प्रश्नं श्रुत्वा रोदितुम् आरब्धवती। सा उक्तवती, महोदय, भवान् किं पृच्छति? अहं भवतः पत्नी अस्मि। स्वपत्नीं भवान् एवं पृच्छति, भवत्याः नाम किं? भवती किमर्थं मम कुटीरम् आगतवती इति? एतस्य अर्थः कः? अहं भवतः धर्मपत्नी अस्मि। तत् श्रुत्वा वाचस्पतिमिश्रः प्रत्युत्तरं दत्तवान्, अहं न जानामि, मम विवाहः कदा अभवत्, कृपया तद्विषये वदतु। तदा प्रवृत्तं सर्वं कार्यं वाचस्पतिमिश्रं सूचयति, वदति तस्य पत्नी। एवं वाचस्पतिमिश्रस्य दुःखं भवति। मम यौवनकाले विवाहः अभवत्। एतस्य व्याख्यानग्रन्थस्य कारणेन अहं सर्वं विस्मृतवान्। इदानीं मम मनसि पश्चात्तापः भवति। अतः हे पत्नी, पश्चात्तापरूपेण अहमेकं कार्यं कर्तुमिच्छामि। एतस्य व्याख्यानग्रन्थस्य ग्रन्थनामलेखनम् अहं न कृतवान्। सर्वस्यापि ग्रन्थस्य लेखनानन्तरं नामलेखनम् अनिवार्यम्। अतः अस्य ग्रन्थस्य नाम अहं भवत्याः नाम एव दातुमिच्छामि। अतः भवती कृपया नाम वदतु। तदा तस्य पत्नी स्वनाम उक्तवती। किं नाम आसीत्? सा उक्तवती, मम नाम भामती। भामती इति तस्याः नाम। अतः वाचस्पतिमिश्रः स्वस्य ब्रह्मसूत्रव्याख्यानग्रन्थस्य नाम भामती इति कृतवान्। मित्राणि, अद्य अस्माकं समाजे संस्कृतक्षेत्रे
वेदान्तक्षेत्रे ब्रह्मसूत्राणाम् अध्ययनाय लभ्यमानम् उत्तमं पुस्तकं नाम वाचस्पतिमिश्रस्य भामतीव्याख्यानम्। संस्कृतपण्डितानां जीवनम् एवमासीत्। स्वस्य शरीरविषये ते कदापि चिन्तनं न कृतवन्तः। स्वार्थं तेषां मनसि न आसीत्, परार्थमेव ते चिन्तितवन्तः। एवं परार्थचिन्तकाः, स्वार्थस्य विरोधिनः संस्कृतपण्डिताः सहस्रशः भारते जन्म प्राप्तवन्तः। तेषाम् औदार्येण, तेषां साहाय्येन, तेषां प्रेरणया अद्य वयं सर्वे आनन्देन संस्कृतभाषां पठितुं शक्नुमः। मित्राणि, तदर्थं वयं कृतज्ञतां प्रदर्शयामः। मादृशाः संस्कृतशिक्षकाः स्वार्थाः। अहं, मम पत्नी, मम परिवारः, मम पुत्राः, मम उद्योगः, मम वेतनम् इति सर्वं मच्चिन्तनम् अहं करोमि, मदधीनं चिन्तनम् अहं करोमि। समाजविषये कदापि मम अधिकं चिन्तनं न भवति। तेनैव कारणेन संस्कृतभाषा समाजात् दूरं गच्छति। इदानीम् ईश्वरस्य अनुग्रहेण पुनरपि एषा संस्कृतभाषा समाजजीवनं प्रति आगच्छन्ती अस्ति। विश्वसंस्कृतप्रतिष्ठानस्य, संस्कृतभारत्याः एवं अन्येषां संस्कृतसङ्घटनानां नितान्तपरिश्रमेण संस्कृतभाषा भारतस्य प्रतिगृहं प्रतिजनम् आगम्यमाना भवति। अतः तस्मिन् आन्दोलने, तस्मिन् कार्ये, तस्मिन् कर्मणि समाजस्य वयं सर्वेपि स्वस्य भागं दद्मः, स्वकीयम् अनुभवं दद्मः, स्वकीयं चिन्तनं दद्मः। एवं संस्कृतप्रचारकार्यमिदं विश्वव्यापी भवेत्। तदा एव अस्य संस्कृतदिनस्य सार्थकता भवति। नो चेत् दिनाचरणम् इव वृक्षदिनम्, अहिंसादिनं, स्वतन्त्रतादिनं, रिपब्लिक् दिनम् एवं किमपि एकं दिनाचरणम् इव संस्कृतदिनमपि गच्छेत्। एवं न। स्वातन्त्र्यदिनस्य तस्मिन् दिने भारतस्य प्रेम प्रदर्शयन्ति, स्वतन्त्रताध्वजम् उन्नयन्ति, अहं भारतीयः, जय हिन्द इति मुद्रावाक्यमपि वदन्ति। किन्तु तदनन्तरदिनेषु देशप्रेम दृष्टिपथे कदापि न भवति। परिस्थितिदिने वृक्ष आरोपणं कुर्वन्ति, सस्य आरोपणं कुर्वन्ति, तदनन्तरदिनेषु सस्यसेचनं न भवति, वृक्षपरिपालनं न भवति। एवं दिनाचरणं न भवेत्। वस्तुतः संस्कृतप्रेमिणामस्माकं, संस्कृतज्ञानामस्माकं कृते संस्कृतदिनस्य आचरणं कथं? मित्राणि, वर्षे 65,300 दिनानि। एतेषु दिनेषु प्रतिदिनं वयं संस्कृतकार्यं कुर्मः, संस्कृतं पठामः, पाठयामश्च। 364 दिनेषु यत् वयं कृतवन्तः संस्कृतभाषायाः कृते, तेषां कार्याणाम् आकलनं संस्कृतदिने भवेत्। 364 ദിവസങ്ങൾ നമ്മൾ ചെയ്ത സംസ്കൃത ഭാഷാപരമായ പ്രവർത്തനങ്ങളുടെ ഒരു കണക്ക് കൂട്ടുന്ന ദിവസമാണ് സംസ്കൃത ദിനം. ഈ കഴിഞ്ഞ കാലത്ത് ഈ ഭാഷയ്ക്ക് വേണ്ടി ഞാൻ എന്ത് ചെയ്തു, ഇനി വരും കാലത്തിൽ ഈ ഭാഷയ്ക്ക് വേണ്ടി എനിക്ക് എന്ത് ചെയ്യാനുണ്ട്, ഇത് രണ്ടും തോലനം കൃത്വ വയം ചിന്തയാമः. തദർത്ഥം വിദ്യമാനം സുദിനം സംസ്കൃതദിനം. മിത്രാണി, अन्यथा अन्यत् दिनाचरणम् इव संस्कृतदिनाचरणमपि व्यर्थं भवेत्। एवं न। यावत् कालपर्यन्तम् अहं जीवनं करोमि, यावत् कालपर्यन्तं मम नासिकायाः श्वासस्य निर्गमः भवति, तावत् कालपर्यन्तं संस्कृतभाषायाः प्रचारे अहं भवामि, संस्कृतभाषायाः पाठने अहं भवामि, संस्कृतभाषायाः पठने अहं भवामि। एवं संस्कृतभाषां समाजव्यापिनीं कर्तुम् अहं
सर्वदा प्रयत्नं करोमि इति एकं दृढं निश्चयम् अस्मिन् संस्कृतवाराघोषसन्दर्भे वयं कुर्मः। गतवर्षस्य संस्कृतवाराघोषसन्दर्भे 7 दिनेष्वपि एवं संस्कृतभाषाविषये, संस्कृतदिनविषये, शास्त्रविषये एवं भाषणानि कृतवान् आसम् अनेनैव माध्यमेन। बहवः तत् दृष्टवन्तः, अभिप्रायं सूचितवन्तश्च। तेषु केचन पृष्टवन्तः, महोदय अस्मिन् वर्षे एतत् किमपि न करोति वा इति। अस्मिन् वर्षे विशिष्य अहम् इदानीं किञ्चित् भावात्मकं चिन्तनं कुर्वन्नस्मि। तस्य संस्कृते वदामि चेत् कदाचित् अर्थं न अवगच्छन्ति। अहं पासिटिव् थिङ्किङ्ग् कुर्वन्नस्मि। केवलम् अहं न, कुटुम्बसमेतं वयं पासिटिव् थिङ्किङ्ग् कुर्वन्तः स्मः। तन्नाम वयं सर्वे पासिटिव् स्मः। अतः किञ्चित् मानसिकरूपेणापि सज्जता न आसीत् इति कारणेन अस्मिन् वर्षे सप्ताहं यावत् एवं न कृतवान्। केवलम् अद्य समापनदिने अद्य किञ्चित् भवतां सर्वेषां पुरतः वदामि इति चिन्तितवान्। मित्राणि, अन्ते एकमेव कार्यम् उक्त्वा अहं विरमामि। भारतस्य आत्मा भवति संस्कृतभाषा। ज्येष्ठाः वदन्ति, कदाचित् वयम् एकस्मिन् प्रकोष्ठे उपविशामः। प्रकोष्ठे अन्धकारः भवति, प्रकाशः नास्ति। प्रकाशः नास्ति चेत् किं करणीयं? भित्तौ यत्र पिञ्जः भवति, स्विच् भवति, तस्य नोदनं करणीयं। पिञ्चनोदनेन दीपः ज्वलति। अत्र पिञ्चः अस्ति, अहं नोदनं करोमि, किन्तु प्रकाशः न ज्वलति। अस्तु, अत्र स्विच् दोषः स्यात्, तत्र गत्वा पश्यामि इति तत्र गत्वा पिञ्चस्य नोदनं करोमि, तत्रापि दीपः न ज्वलति। अन्यं प्रकोष्ठं गच्छामि, अन्यस्मिन् प्रकोष्ठे पश्यामि, तत्रापि पिञ्चस्य दोषः। तर्हि किं कारणं स्यात्? अहं गत्वा अन्विष्टवान्। अन्वेषणे ज्ञातं यत् गृहस्य मेन् स्विच् एव आफ्। गृहस्य मेन् स्विच्, मुख्यपिञ्चः यः अस्ति, सः मुख्यपिञ्चः मेन् स्विच् निष्क्रियम् अस्ति। अतः शीघ्रम् अहं किं करोमि? तत् मेन् स्विच् अहम् आन् करोमि, क्रियाशीलं करोमि। तेन गृहे सर्वत्र प्रकाशस्य व्यापनं भवति। मित्राणि, यदि भारतस्य विकासः न भवति, भारतीयानां प्रगतिः न भवति, तस्य कारणं किं? भारतस्य मेन् स्विच् आफ् अस्ति। भारतस्य मुख्यपिञ्चः निष्क्रियः अस्ति। तस्य मुख्यपिञ्चस्य नोदनेन, तस्य क्रियाशीलत्व सम्पादनेन पुनरपि भारतस्य विश्वगुरुस्थानं वयं द्रष्टुं शक्नुमः। मित्राणि, तदेव मेन् स्विच्, भारतस्य तदेव मेन् स्विच् भवति संस्कृतभाषा। अतः एव पुनः पुनः संस्कृतभाषायाः पुनरुज्जीवनं करणीयं, पुनः प्रतिष्ठापनं करणीयम् इति वारं वारं वयं वदामः। विना संस्कृतं भारतस्य गतिः अग्रे न भवति। विना संस्कृतं भारतस्य विकासः न भवति। अतः संस्कृतभाषां पुनः आनयामः समाजजीवनं प्रति। ग्रन्थेषु न, समाजजीवनं प्रति आनयामः। नित्यव्यवहारे संस्कृतस्य प्रयोगं कुर्मः। संस्कृतजनाः परस्परं संस्कृतेन वयं भाषणं कुर्मः। एवं विविधैः चिन्तनैः यदि वयं कार्यं कुर्मः, तर्हि अचिरादेव कालेन एषा संस्कृतभाषा जनभाषा भवेत्। अतः मित्राणि, सर्वान् अहं नमस्करोमि अस्मिन् संस्कृतवारवेलायां। पुनरेकवारं भवतां सर्वेषां नमस्कारं कृत्वा विरमामि। जयतु संस्कृतं, जयतु भारतम्।